श्रीनिवासः परमागतिर्नः वक्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसे भूरकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः वयतु विजयता सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमावेदाक्षोभामानं महीयते धान्यं धनं बहुपुत्रलाभं शतसंवत्सरं दीर्घायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं नमानं भवति शतायुः पुरुषश्वरेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। धन्दुरितात्यग्निः तारग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले चतुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं मारयानव्योऽस्मान् हस्तिभिर्दुर्गाणि विश्वा ऊष्य पृथिवी बहुलानपूर्वी भद्रः जातवेदस्यन्धन्ननापादुरितादिपर्षि अग्ने त्रिलं मनसा तृणानोऽस्माकं भोज्यविजातनूनां पृथुराजिरकं दहमानमुग्रमग्निकं हुवेम परमात्यधस्तात् दुर्गाणि विश्वाक्षामद्देवो अधिदुरिताग्निः प्रोषणेभ्योद्धरेषु धनात्यहोतानं यस्य दुःसीषे प्रतिष्ठति।